में सिद्धासन स्तवन का जो पंच श्लोक है, उन पंच श्लोकों का पाठ कर रहा हूं, बोल रहा हूं। आप संपूर्ण पवित्रता के साथ मेरे साथ बैठे, भावनाओं के साथ बैठे, आपका मानस बिल्कुल मेरे साथ जुड़ा हुआ हो, शरीर का अंग प्रत्यंग आप हिले डुले नहीं। ये शरीर आप साधक हैं। साधक का मतलब है शरीर को साधयति साधक। जो शरीर साधक है, मैं बैठा हूं तो 5 घंटे अगर बैठा रहूं तो बैठा रहूंगा, फिर इस प्रकार से बार बार हिला डुलूंगा नहीं, बड़ा की तरह नहीं जी रहूंगा। ये तो छोटा सा जीवन का क्षण है कि हम साधक बन करके खड़े रह सकें, अपने पूर्वजों के दर्शन कर सकें, अपने पूर्वजों को आह्वान कर सकें, उनको यहाँ स्थापन कर सकें, बुला सकें और उस दीक्षा को प्राप्त कर सकें। सिद्धाश्रमोऽयं परमं पवित्रं प्रदेयं क्षणैर्वै चिन्त्यं विचिन्त्यं ऋषयो सदां पूर्वमदैव रूपं देवो त्वमेवं शरणं नमामि। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव विद्यालयं त्वमेव त्वमेव सर्वं मम सदिव्यभूमं विचिन्त्य रूपम् सूर्यो सदा वै परिपूर्ण नित्यं देवो न देव दुर्लभमेव नित्यं पूर्णं सदा वै पूर्णं मना वै त्वमेव माता च पिता न स्वर्गोऽपि देवं न भूमोऽपि देवं न चिन्त्यं च देहं सिद्धाश्रमोऽयम् अनिन्द्यम् अचिन्त्यम् अविरूपकल्पं स्वदेवं प्रणम्यं सदैवं नमामि। त्वमेव माता पुण्यभूमिं ज्ञानं विचर्यं सूर्यो सदां देववदैव तुल्यं समुद्रोऽवतां पूर्णमदैव रूपं सिद्धाश्रमोऽयं प्रणमं नमामि। त्वमेव माता भाग्यरूपं यजिह्वास्वरूपं यवाणी स्वरूपं गुरुर्वै स्वरूपं देवस्वरूपम् आत्मस्वरूपं सिद्धाश्रमोऽयं प्रणमं नमामि। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। और सिद्धाश्रम स्तवन के बाद हम अत्यंत हाथ जोड़ते हुए विगलित कंठ से पूर्ण भावनाओं के साथ, हृदय के साथ, पूर्ण सम्मान और विचिंतता के साथ सिद्धाश्रम के आराध्य देव भगवत्पाद गुरुदेव स्वामी सच्चिदानंद जी का आह्वान आपकी तरफ से मैं उन श्लोकों के माध्यम से करूंगा जिसके माध्यम से मैं अवश्य ही शिष्य की आवाज सुनते ही हैं, क्योंकि वे स्वयं अपने आप में ही अत्यंत देव मूर्ति हैं, प्राण स्वरूप हैं। और मैं निखिलेश्वरानंद इन समस्त शिष्यों की तरफ से अत्यंत भावनाओं के साथ में उनका स्तवन कर रहा हूं, उनका आह्वान कर रहा हूं, उनसे प्रार्थना कर रहा हूं कि इस अद्वितीय अवसर पर वे यहाँ उपस्थित हों, उनकी कृपा दृष्टि हम पर बरसे, उनका स्नेह सिक्त हाथ हमारा प्रत्येक शिर अनुभव करे और हम जीवन में उस पुण्य के अभिलाषी बन सकें, हम गर्व से कह सकें कि निराकार रूप में भी, अदृश्य रूप में भी हमारे बीच में इतना अद्वितीय व्यक्तित्व उपस्थित रहा जिनके सानिध्य में हमने दीक्षा प्राप्त की। इसीलिए आप भी उतनी हृदय के साथ, समझता के साथ, अपनी भावनाओं के साथ उनका स्तवन कर सकेंगे। गुरुर्वै स्वरूपं पूर्णस्वरूपं चैतन्यमूर्तिं दिव्यस्वरूपं ज्ञानोदय पूर्णमदैव नित्यं गुरुदेव तुभ्यं प्रणम्यं नमामि। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या त्वमेव त्वमेव सर्वं मम देव देव। न जानामि ज्ञानं न तीर्थं न ध्यानं न मन्त्रं न तन्त्रं न योगं वदामि। न जानामि देवो न शब्दो यथार्वै गुरुर्वै प्रणम्यं गुरुर्वै प्रणम्यं। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या त्वमेव त्वमेव सर्वं मम देव देव। आवाहयामि मम देवरूपम् आवाहयामि मम प्राणरूपम् आवाहयामि आत्मस्वरूपम् गुरुर्वै प्रणम्यं गुरुर्वै प्रणम्यं। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या त्वमेव त्वमेव सर्वं मम देव देव। त्वं वसुदेवं पूज्यं नैवं करस्थं न पादं न ज्ञानं न चिन्त्यं त्वमेव शब्दं अभिभूत नित्यं गुरुर्वै प्रणम्यं गुरुर्वै प्रणम्यं। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या त्वमेव त्वमेव सर्वं। देव देव। अनाथो दरिद्रो जरारोगयुक्तो महाक्षीण दीन सदा जाड्यवगता विपत्ति प्रविष्ट सदाहं भजामि गुरुर्वै शरण्यं गुरुर्वै शरण्यं। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। त्वं मातृरूपं पितृस्वरूपं गुरुर्वै स्वरूपं सखा वै स्वरूपं ज्ञानस्वरूपम् आत्मस्वरूपं गुरुर्वै प्रणम्यं गुरुर्वै प्रणम्यं। महामोहदेहं न पापं न चिन्त्यं न ज्ञानं न रूपं न जानामि शब्दं न जानामि मन्त्रं गुरुर्वै शरण्यं गुरुर्वै शरण्यं। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुः च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। असुरलिखितमं गुरुदेव शब्दम् आत्मलिखित्वं गुरुदेव शब्दं प्राणलिखित्वं गुरुदेव शब्दं गुरुर्वै प्रणम्यं गुरुर्वै प्रणम्यं। त्वमेव वै प्रणम्यं आवाहयामि आवेम्बतां पूर्णमदैव देवं गुरुर्वै प्रणम्यं गुरुर्वै प्रणम्यं। त्वमेव माता च पिता त्वमेव त्वमेव सर्वं सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। न मन्त्रो न तन्त्रो न योगं न ध्यानं न ज्ञानं न चिन्त्यं न वैर्यं न चिन्त्यं अठं पूर्वमेवं साल्यं सुलत्वं गुरुर्वै प्रणम्यं गुरुर्वै प्रणम्यं। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। आवाहयामि परिदेव रूपम् आवाहयामि परिपूर्णरूपम् आवाहयामि ज्ञानस्वरूपं गुरुर्देव नित्यं गुरुर्वै प्रणम्यं। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। हम तो बिल्कुल एक छोटे से बालक की तरह हैं, न हमें मंत्र आता है न तंत्र, न हमें ज्ञान आता है न हमें ध्यान। हमें तो यह भी ध्यान नहीं है कि आपका आह्वान कैसे किया जाए, हमें तो यह भी ज्ञान नहीं है कि आपकी पूजा कैसे की जाए। आपके हमारे बीच में इतना अधिक अंतर है कि एक बूंद और समुद्र के बीच में जितना अंतर हो सकता है, मगर इसके बावजूद भी हम आपके पुत्र हैं, हम आपके तनय हैं और एक पुत्र को अधिकार है, हक है, ये उसकी इच्छा है कि वह इच्छा को अपने पिता के सामने, ज्ञान स्वरूप के सामने व्यक्त करे और उसी इच्छा के वशीभूत होकर के हम सब केवल आंसुओं का हार लेकर के, दोनों हाथों को करबद्ध जोड़ते हुए, अपने प्राणों को आपके सामने रखते हुए केवल इतनी सी प्रार्थना कर रहे हैं कि आप उपस्थित हों और आपकी उपस्थिति में हम उस दिव्य दीक्षा को प्राप्त कर सकें जो हमारे जीवन की एक पुण्य राशि धरोहर बन सकेगी। गुरुर्देवतं वै सदा देवरूपं सच्चिदानन्दरूपं प्राणस्वरूपम् आत्मोवताम् अश्रुतैवारम् आवाहयामि आवाहयामि। त्वमेव माता त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव त्वमेव माता च पिता त्वमेव बन्धुश्च सखा परिवार दासन प्राप्त मुक्ताय परम गुरुवे उपस्थित साक्षी रूपेण दीक्षा कर्म सदीक्षायां ससिद्धासं प्रवेश सिद्धांतस्वरूपं दर्शनं सा एतस्यात् तां पूर्वा तुभ्यं संप्रददेः। अब आप उनका पूजन करें अपने मानसिक रूप से भगवत्पाद गुरुदेव का। तत्रादुषां पूजनान्ति अधास्मानं प्राणस्वरूपं कुम्पां वस्त्रं सुनादिपूर्व अधास्मानं स्थानं समर्पयामि। देहस्वरूपं सा चैतन्यम् आत्मस्वरूपं सा देवं वस्त्रं समर्पयामि। तत्रादु संपूर्ण भावनात्मक विचार रूपं सा देवं तत्रादु पूर्णं अनर्यतो समर्पयामि। मा तत्रादु सर्वस्वरूपम् आम आयामि सर्वस्वं प्रदक्षिणां रूपं तां नैवेद्यं कुरु तुभ्यं सम्प्रदे। इदमिदं भो ज्योतिः तां पूर्वा ज्योतिस्वरूपं तां मम हृदये स्थापितं तां सच्चिदानन्दान्ति स्वां पूर्वाधास्मानं गुरुदेव तां तादात्मकां पूर्वाधास्मानं सम्प्रदे। समस्त वसिष्ठ विश्वामित्र गर्ग त्रिकाण पुलस्त्य समस्त देव देवेषु ऋषिषु मुनेषु गन्धर्वेषु किन्नरेषु चैतन्यं ममेच्छां भावनां तां तुभ्यं सम्पर्पयेमस्तं ज्योति पूर्वा अथास्मानं शिखाबन्धनं ज्योति गांठ लगा दो। मानस कोकुमय मान आयुष्मानो गोकुमानो अश्वेकुमानो वीरांतमानो वज्री हवं वाहवामहे तत्रादु भस्मनं लाटे भस्म लगा दो। ओम प्रायुगं चन्द्रदेः कसितसितायुगं जगदेवी क्षितायुगं सुत्रायुगं तां पुरुषं भस्मनां लाटे सां पुरुषां भस्मां सिद्धिं तत्रा तो गुरु प्रार्थयेत। गुरुर्माता गुरुर्पिता गुरुदेवो महेश्वरा गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ज्ञानमूलं गुरुमूर्तिर्पूजामूलं गुरुपरं मन्त्रमूलं गुरुवाक्यं मोक्षमूलं गुरुकृपा। मूकं करोति वाचालं पङ्गुं गिरिं यत्कृपात्महं देव परमानन्दं माधवं। गुरुचरणे गुरु समर्पयामि। निखिलेश्वरानन्दां तां पुरुषां तास्मानं मम समस्त शरीर प्राण चैतन्य त्वां हस्ते प्रदक्षिणां तां विद्यामि तां हरिपूरां मनः मस्तापूरां स समस्त सुख सौभाग्य धनधान्य यत् प्रदिशाम् ऐश्वर्य अभिवर्धये तां पुरुषां सिद्धासं दर्शनं तां वृन्दी पूर्वासां चैतन्यरूपं अथास्मन्तुभ्यं सम्प्रदे। अब आपके सामने जो यंत्र है वो दाहिने हाथ में लीजिए, राइट हैंड, और हाथ सीधा कर लीजिए। दासं प्राप्ति मुक्ताय ऐश्वर्यवर्धये तां पूर्वासा चिन्तयामि। नमस्तां अथास्मानं सत्कृते कल्याणत्वां पूर्वा अथारे मम शान्ति पूर्वा मसि पूर्वा श्री सा समस्त उपस्थित साक्षी रूपेण अनुपस्थितम् उपस्थितं सा दर्श्यम अदर्श्यम सा समस्त ऋषियाति गोत्रोत्पन्नो हम अपना गोत्र स्मरण करें। अमुक नाम हम नाम स्मरण करें। तो हम सिद्धाश्रम दीक्षा प्राप्ता निमित्तम निखिलेश्वर देता पूर्वास्म साक्षीभूत रूपेण सा चिन्तयामि सा स्वामी कल्याण त्वां पूर्वा सा चिन्तयामि सा चिन्त्यम् आदि पूर्वा सा नेति पूर्वास्मि अंगम चंटंतम तुम यन संबिंदुराल मदया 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 जागरे जागरे थोड़ा थोड़ा दीपम दीपम कुरु कुरुताम एकस्यां पूर्वासा स्वामी सिद्धे कल्याण त्वां पूर्वा सा चिन्तयामि वादि ईर्ष्यां स्वामी सिद्धे कल्याण त्वां पूर्वो सा दीर्घा सा चैतन्यं परिपूर्णा स्वामी पूर्वास्मि सर्वात्मानां तथा स्वामी सिद्धे पूर्वा सा चिन्तयामि समस्त हृदय पक्षेषु वाम पक्षेषु ज्ञान पक्षेषु चेतना पक्षेषु समस्त प्राण पक्षेषु रोग प्रतिरोग पक्षेषु समस्त पक्षेषु आवायामि तां पूर्वा अथास्मानं सकृते कल्याण यंत्रे स्थापितं तां पूर्वजन्मानि भवन्ति समस्त दोष निवारणार्थं ये जन्मानि समस्त दोष निवारणार्थं तथा पूर्वा अथास्मानं सिद्धाश्रम प्राप्ति प्राप्तनिमित्ताय समस्त सिद्धिर्भवतु मे तानि विविध गोत्रेभ्यो विविध साधनाभ्यो सिद्धिर्भवतु मे अथास्मानं सुख सौभाग्य ऐश्वर्य प्राप्तये तथा नवरात्र देशे पूर्वासां चैतन्यं तथास्मानं सत्ते कल्याण त्वां पूर्वासा चिन्तयामि नमस्तामतस्मानं साधिपति दीर्घो यत्वाय बलाय वर्षस्पदत्वाय सहस्रामधो जीव सर्वस्तां पूर्वासाधिपति नमा चिन्तयामि पूर्वस्यां तस्मानं श्रुति कल्याण त्वं दीर्घो सा चिन्तयामि पूर्वस्यां तस्मानं श्रुति कल्याण त्वां पूर्वादिग्रहं सा चिन्तयामि तस्मानं श्रुति गातां पूर्वो सा चैतन्यं परिपूर्णाथ सा दिव्य ज्ञान प्रकाशनार्थाय सा ऋग्वेद यजुर्वेद सामवेद अथर्ववेद समस्त वेदोपवेद उपनिषदोपासां सन्ति सदष्टोत्तरम् उपनिषदो सा ज्ञान मस्तिष्के हृदये स्थापितं वा पूर्वा वेदस्वरूपं स्थापयामि ब्रह्म स्थापयामि विष्णु स्थापयामि रुद्र स्थापयामि लक्ष्मी स्थापयामि काली स्थापयामि समस्तस्मात् विद्यां स्थापयामि एतस्मात् पूर्वा सा चिन्तयामि अथा स्वामं सिद्धे कल्याण त्वां पूर्वा सा चिन्तयामि नमस्ते स्वाति पूर्वा मम गुरुभ्यो सां पूर्वा मम प्राण चक्षु श्रोत्र घ्राण जिह्वा देह रोम प्रतिरोम त्वां चरणे समर्पयामि त्वां आज्ञां परिपालय त्वां चित्ते मम चित्ते त्वं देह मम देह त्वं प्राण मम प्राण तां गुरुवे शिष्यं शिष्यं गुरुवे सा एकनिष्ठं भवति सां पूर्वा अथा स्वामं चिन्तयामि नमस्ते पूर्वा अथा स्वामं सुखे दुःखे पूर्वा सा चिन्तयामि नमस्ते के स्वर्ते न्याससंबन्धभावस्मि सा चिन्तयामि नमस्ते तुभ्यं संप्रदितं श्याम जिज्ञासी पूर्वा सा चिन्तयामि नमस्ते पूर्वो अन्ता पूर्वा पूर्वा सा पूर्वा सा चिन्तयामि नमस्ते नमस्ते आं पूर्वा तस्मानं सर्वे कल्याण त्वां पूर्वा सर्वदि पूर्वामति सिद्धासं सां विशिष्ट विश्वामित्र गर्गत्रि गणान् पुरुस्त्य ऋषि सर्वमुनिय साब्दी भगवत्पाद सच्चिदानन्दात् कर्णितोति समस्त दर्शनं सा देह दर्शनं प्राण दर्शनं चिन्त दर्शनं आत्मदर्शनं समस्त देह रूप रूपेषु तं संपूर्वा पूर्वा सा चिन्तयामि नमस्ते प्रिय पापो सुभो नमस्ते स्थानार्थे भगवत्सुपा पादि पूर्वा तस्मानं सर्वते कल्याण त्वं दीर्घा सा चिन्तयामि तुभ्यं सम्पद्यो शान्ति शान्ति शिवे शान्तिरापः शान्तिरौपदया शान्ति वनस्पतया शान्ति विश्वे वेदा शान्ति शान्ति स्वरूपं शान्ति शान्तिरेव शान्ति सामा शान्तिरेव पूर्णमदाय पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते इति तिरुवायुपान्ते पादुकां पूजनं कुर्यात्। इनके पास पादुका हो आप ले सकते हो, उनको दाहिने हाथ में लीजिए। सा पादुके देवतास्मानं सत्य करणार्थं सा चिन्तनं पूर्वार्थस्मानं चिन्तयामि सा एते करणार्थं ये भवतास्मानं सा नैते भूतात्मे सर्वाणि पादुका पूजनान्ते मम पादुका प्राणा ये प्राण देह ये देह जीव ये देव सदाशिव मां गुरुत्वं सर्वति उपस्थिति साक्षीभूत रूपेण मार्गदर्शनं सा कृते कल्याणार्थं मम गणे शुभ सौभाग्य धन धान्य प्रतिष्ठां ईश्वर विवर्धे तां उपस्थिति साक्षी रूपेण मम गृहे साक्षिदास पूर्वा चैतन्य रूपेण मम गृहे पूर्ण रूपेण मम गृहे आत्मस्वरूपेण त्वां मम गुरु आवाहयामि स्थापयामि सा चिन्त्यम् अचिन्त्यं वा पूर्वा अथस्मि तुभ्यं संप्रदे। नीचे रख दीजिए और एक बार आंख बंद करके बैठ जाओ, आवाज ही होगी तो सुनना नहीं चाहिए। आप एक बार पूरे सीधे बैठ करके और मैं ओम की ध्वनि करूंगा, तब आप ध्यान मुद्रा में होंगे, सिद्धाश्रम प्राप्ति मुद्रा में। ऐसा अनुभव हो कि मैं अपने इस शरीर को अंगुष्ठ बना के, अंगूठे के जितना शरीर को बना के अंगुष्ठ रूपेण उस सिद्धाश्रम में जा रहा हूँ और मैं वापिस शरीर में लौट रहा हूँ। मैं बार ओम करूँ तब वापिस चेतन रूप में आ पाऊंगा। हरिः ओम्। मैं इस पुण्यदायी अवसर पर अधिकारपूर्ण स्वर से सिद्धाश्रम के समस्त योगियों की तरफ से भी और गुरु के रूप में अपनी तरफ से भी मैं आप सभी उपस्थित और अनुपस्थित शिष्यों को हृदय से आशीर्वाद देता हूं कि आपके मनोरथ सफल हों, आप सिद्धिपूर्ण हों, आप दिव्य चेतना युक्त हों और अपने जीवन में आप सिद्धाश्रम प्राप्ति कर सकें और निश्चय ही और हर हालत में सिद्धाश्रम प्राप्ति होगी ही। मैं ऐसा ही आपको हृदय से आशीर्वाद देता हूँ।